ಶ್ರೀ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿ ಓಂ ಕಳ್ಯಾಣ್ಯೈ ನಮಃ ಓಂ ತ್ರಿಪುರಾಯೈ ನಮಃ ಓಂ ಬಾಲಾಯೈ ನಮಃ ஓம் மாய நம ஓம்புர சுந்தை நம சுந்தை நம ஓம் சௌவாயம் க்ளீங்காரியை நம சர்வமாயை நம ஓம் ஹீங்காரியை நம ஓம் ஸ்கந்தை நம பராயை நம ॐ पञ्चदशाक्षर्य नमः ॐ त्रिलोक्यै नमः ॐ मोहनाधीशायै नमः ॐ सर्वेश्वर्यै नमः ॐ सर्वरूपिण्यै नमः ॐ सर्वसंक्षोभिण्यै नमः ॐ पूर्णाय नमः ॐ नवमुद्रेश्वर्यै नमः ॐ शिवायै नमः ॐ अनङ्गकुसुमायै नमः ॐ ख्यातायै नमः ॐ अनङ्गायै नमः ॐ ॐ भुवनेश्वर्ये नमः ॐ जप्यायै नमः ॐ स्तव्यायै नमः ॐ श्रुत्यै नमः ॐ नित्यायै नमः ॐ नित्यक्लिन्नायै नमः ॐ अमृतोद्भवाय नमः ॐ मोहिन्यै नमः ॐ परमाय नमः ॐ आनन्दायै नमः ॐ कामेश्यै नमः ॐ तारुणायै नमः ॐ कामेशतरुणाय नमः ॐ कलायै नमः ॐ कलावत्यै नमः ॐ भगवत्यै नमः ॐ पद्मरागकिरीटिन्यै नमः ॐ सौगन्धिन्यै नमः ॐ सरिद्वेण्यै नमः ॐ मन्त्रिण्यै नमः ॐ मन्त्ररूपिण्यै नमः ॐ तत्त्वत्रय नमः ॐ तत्त्वमय नमः ஓம் சிதா நம ஓம்புரவாசி நம ஓம் ஸ்ய நம ஓம் மத்தியை நம ॐ महादेव्यै नमः ॐ कौलिन्यै नमः ॐ परदेवतायै नमः ॐ कैवल्यरेखायै नमः ॐ वसिन्यै नमः ॐ सर्वेश्वै नमः ॐ सर्वमातृकायै नमः ॐ विष्णुस्रे नमः ॐ देवमात्रे नमः ॐ सर्वसम्पत्प्रदायिन्यै नमः ॐ किङ्कर्यै नमः ॐ सुरापानानुमोदिन्यै नमः ॐ आ धाराय नमः ॐ हितपत्निकायै नमः ॐ स्वाधिष्ठानसमाश्रयायै नमः ॐ अनाहताब्जनिलयाय नमः ॐ मणिपूरसमाश्रयायै नमः ॐ आज्ञायै नमः ॐ पद्मासनासीनायै नमः ॐ विशुद्धस्थलसंस्थितायै नमः ॐ अष्टात्रिं सत्कलामूर्त्यै नमः ॐ सुषुम्नायै नमः ॐ चारुमध्यमायै ஓம்ோகேஸ்வ முய நம பரபிரஸ்வரு நம ஓம் சத்துபு நம ஓம் சந்திரச்சூடா நம ஓம் புராணா நம ஓம் ஐங்காரவி நம ஓம் மகாவிய நம ॐ ऐङ्कारादिमहाविद्यायै नमः ॐ पञ्चप्रणवरूपिण्ये नमः ॐ भूतेश्वर्यै नमः ॐ भूतमयै नमः ॐ पञ्चसद्वर्णरूपिण्ये नमः ॐ षोढान्यासमहाभूषायै नमः ॐ कामाक्ष्यै नमः ॐ दशमातृकायै नमः ॐ आधारशक्त्यै नमः ॐ तरुण्ये नमः ॐ लक्ष्म्ये नमः ॐ त्रिपुरभैरव्यै नमः ॐ शाम्भव्यै नमः ॐ सच्चिदानन्दायै नमः ॐ सच्चिदानन्दरूपिण्यै नमः ॐ माङ्गल्यदायिन्ये नमः ॐ मान्याय नमः ॐ सर्वमङ्गलकारिण्यै नमः ॐ योगलक्ष्म्यै नमः ॐ भोगलक्ष्म्यै नमः ॐ राजलक्ष्म्यै नमः ॐ त्रिकोणगाय नमः ॐ सर्वसौभाग्यसम्पन्नाय नमः ॐ सर्वसम्पत्तिदायिन्यै नमः ॐ नवकोणपुरावासाय नमः ॐ बिन्दुत्रयसमन्वितायै नमः इति श्रीबालात्रिपुरसुन्दरी अष्टोत्तरशत् समाप्तः